ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र स्वादिसन्धिप्रकरणं पठन्तः स्मः। अस्य प्रकरणस्य अस्माकं क्रमे अष्टमः पाठः गतपाठः प्रवृत्तः। तत्र सर्वादौ तावत् हलिसर्वेषाम् इति सूत्रस्य उदाहरणानि अस्माभिः साधितानि। भो देवाः, भो लक्ष्मीः, भो विद्वद्वृन्द, भगो नमस्ते इत्यादीनि। अघो याहि देवानम्याः देवा सन्ति इति। ततः तत्र प्रत्युदाहरणं दृष्टं। नाम हलिपरतः एव अयं सर्वलोपः, नाम सर्वेषां मते लोपः। तत्र देवाजिह देवा इह इत्यत्र तु तत्र हल्परकत्वं नास्ति, अश्परकत्वम् अस्ति। अतः सर्वात्मना लोपः न भवति, लोपशाकल्यस्य इत्यनेन विकल्पेन लोपः भवति इति। तदनन्तरम् अस्माभिः सूत्रं पठितं रोस्सुपि इति। तस्य अह्नः रेफादेशः स्यात् न तु सुपि इति अर्थः दृष्टः। ऋत्वस्य अयम् अपवादः भवति। अपि च प्रकृते प्रसज्यप्रतिषेधः असुपि इत्यत्र आश्रितः भवति। पर्युदासे स्वीकारे तु तत्र सुभिन्ने नञि परतः इत्यर्थः स्यात्। ततः च अहर्वान् इत्यादिषु एव रेफः स्यात्, अहर्भाति इत्यादौ तु न स्यात् इति अस्माभिः दृष्टं तत्र। ततश्च प्रत्युदाहरणं दृष्टम्। अहोभ्याम् इत्यत्र भ्याम् इति प्रत्ययः परतः वर्तते। अतः तत्र ऋत्वमेव भवति, रत्वं न भवति। रत्वं तु अहरः, अहर्गणः इत्यादयः। ततश्च अहन् इति ऋत्वं क्व अहोभ्याम् इत्यत्र पठितम्। तदनन्तरं रूपरात्रिरथन्तरेषु ऋत्वं वाच्यम् इति वार्तिकम् अपि अस्माभिः पठितम्। तत्र रूप, रात्रि, रथन्तर एते शब्दाः यदा परतः भवन्ति तदापि अहन् शब्दस्य नकारस्य ऋत्वं भवति। अहोरूपम् इति रूपं साधितं, गतमहोरात्रिरेषा इति रूपं साधितम्। एकदेशविकृतमनन्यवदिति न्यायं पुरस्कृत्य अहोरात्रः इत्यपि प्रयोगः साधितः समासान्त अच प्रत्ययान्तः। एतावन्ति उदाहरणानि गतपाठे साधितानि। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थम् आसीत्। अत्र नकारस्य रात्रिशब्दपरगत्वाभावात् कथं ऋत्वं ततश्च रोस्सुपीति रत्वे उत्पन्न स्यादित्यत आह एकदेशेति। समीचीनम्। इत्येवम् अयम् आसीत् अष्टमः तत्र पाठः। अधुना स्वादिसन्धिप्रकरणस्यास्य नवमः पाठः अग्रे आरब्धः भवति। नवमे अस्मिन् पाठे आदौ तावत् रूपरात्रिरथन्तरेषु ऋत्वं वाच्यम् इति यद्वार्तिकं तस्य वार्तिकस्य तत्र तन्नाम एकम् उदाहरणं यद् अवशिष्टं ह्यः गतपाठे तद् द्रष्टव्यं। नाम रथन्तरशब्दपरतः अपि
ऋत्वं भवति अहन् शब्दस्य नकारस्य। तत्र अहोरथन्तरम् इति रूपं मूले प्रदत्तं। तत्र व्याख्यायां कथयति अहश्च रथन्तरञ्च इति द्वन्द्वः इति। अहोरथन्तरम् इत्यस्य द्वन्द्वः इत्थम् उच्यते। तत्र रथन्तरं सामविशेषः इति। साम्नः कश्चन भागविशेषः, तस्य नाम रथन्तरम् इति। समीचीनं। तर्हि प्रकृतकर्मधारयः भवति अहश्च रथन्तरञ्च इति कर्मधारये कृते तत्र यतः विग्रहः तथैव खलु दृश्यते अहश्च रथन्तरञ्च इति। नाम तत्र इदम् अहः रथन्तरम् अस्ति इति कस्मिन् प्रसङ्गे तथा कर्मधारयस्य युक्तिः तदर्थं तु सामवेदविषयः अत्र ज्ञेयः विस्तरेण भवतु। नाम अहन् रथन्तर इत्यवस्थायाम् अस्माकं कार्यम् अस्ति अहन् इत्यत्र विद्यमानस्य नकारस्य ऋत्वम्। समीचीनम्। अहरू रथन्तर, ततः तस्य उत्वं केन हसि च, हसपरतः अस्ति एव खलु। अतः अह उ रथन्तर, तदनन्तरं गुणः अहो रथन्तर, सु अं पूर्वरूपादिकं विधाय अहो रथन्तरम् इति तत्र सिद्धं भवति। एवं किल। ततः तत्र एतद्वार्तिकगतः एतावानेव विशेषः। अग्रे वार्तिकमस्ति। कथयति व्याख्याता, इङ्गितं करोति अहरादीनां, मूले पश्यन्तु, अहरादीनां पत्यादिषु वा रेफः इति कथयति। एवं खलु। नाम अहरादयः ये वर्तन्ते केचन शब्दाः, तेभ्यः यदा पत्यादिगणपठिताः शब्दाः परतः भवन्ति तदा विकल्पेन अहरादीनां रेफो भवति इति। एवं खलु। अहन् आदौ येषां ते अहरादयः तेषाम् अहरादीनाम् इति षष्ठ्यन्तं प्रथमं पदं। पत्यादिषु, पतिः आदौ येषां ते पत्यादयः तेषु पत्यादयः। तर्हि गणद्वयम् अत्र शब्दगणद्वयम् अत्र ज्ञातं भवति। अहरादिः कश्चन गणः, पत्यादयः कश्चन गणः वार्तिककृता अत्र दर्शितः वर्तते। समीचीनं। तर्हि कथयति व्याख्याता, किं कथयति पश्यन्तु। ननु अहरादीनामिति रेफविशिष्टस्य उपादानात् रेफस्य रेफविधानं व्यर्थम् इत्यत आह। एवं खलु। नाम अहरादीनाम् इत्यत्र रेफसहितस्य खलु पाठः कृतः वार्तिके। अहरादीनाम् इति कथयति। अहनादीनाम् इति नोक्तवान्। अहरादीनां नाम तत्र रत्वं विधाय उक्तवान् अहरादीनाम् इति। तर्हि रेफविशिष्टस्य नाम रेफसहितस्य उपादानात् अर्थात् ग्रहणात्, प्रकृते यद् ग्रहणं कृतं तस्मात् रेफस्य रेफविधानं, यः रेफः तत्र वर्तते तस्य रेफविधानं व्यर्थम् इति। केन? अहरादीनां पत्यादिषु वा रेफः इति। इत्यत आह किमाह विसर्गापवादः इति। एवं खलु। नाम तत्र रोसुपि इति अस्ति खलु। तेन अहन् शब्दे रत्वं भवत्येव, अथवा अन्येपि अत्र अस्माभिः शब्दाः द्रक्ष्यन्ते तेषां रत्वं प्रकारान्तरेण सिद्ध्यत्येव। तर्हि लब्धः यः रेफः तस्य रेफस्य रेफविधानं कुतः? अनपेक्षितं खलु।
चेत् तत् स्पष्टतार्थं कथयति। विसर्गापवादः, विसर्गः यथा प्राप्तो न भवतु, नाम एकस्मिन् पक्षे यथा विकल्पेन खलु एषा व्यवस्था उच्यमाना वर्तते। वारेफः इत्यस्ति उच्यमाना, तर्हि तत्र विसर्गस्य अपवादः अयं वा स्यात्, नाम विकल्पेन स्यात् एकस्मिन् पक्षे एव, एवं खलु। अतः तदर्थम् इदं वार्तिकम् अपेक्षितं। तच्च उदाहरणेषु भवताम् इतोपि स्पष्टता भविष्यति। उदाहरणं किम् अस्ति? अहर्पतिः इति अग्रिमम् उदाहरणम्। समीचीनं। तत्र अह्नां पतिरिति विग्रहः इत्युच्यते, एवं खलु। तत्र अहन् पति इत्यवस्थायाम् एवं किल, अहन् इत्यत्र यः अस्ति नकारः तस्य रत्वं किल, केन रोसुपि अह्नो रेफादेशः स्यात् नतुसुपि वा न वा, तेन वा पश्यामः। अस्तु, रेफः आगतः, अहरपति, समीचीनम्। इदानीं प्रकृते यः रेफः वर्तते, अहर्पतिः इत्यत्र यः रेफः वर्तते, तस्य रेफस्य खरवसानयोर्विसर्जनीयः इत्यनेन विसर्गः। तत्रापि तदेव कुप्वोः कफ्पौ च इत्यनेन पवर्गे पवर्गस्थपकारे परतः, न पवर्गस्थः एव भवति पकारः, अतः साक्षात् वदेयं यदि युक्तं किं पकारे परतः प्रकृते यः विसर्गः, तस्य विसर्गस्य जिह्वामूलीयत्वं नैव उपधमानीयत्वं विसर्गश्च स्यात्, एवं खलु। तर्हि अहः पतिः, अहः पतिः इत्येवमेव रूपं स्यात्, अहर्पतिः इति तु रूपं न स्यात्। अतः विसर्गम् अपि प्रबाध्य प्रकृतिरेफत्वमेव भवतु, एतदर्थम् अहरादीनां पत्यादिषु वा रेफः इत्यनेन एव वस्तुतः अत्र रत्वम् अथवा रेफत्वम् अथवा रेफविधानं वक्तव्यम्। अहन् इत्यत्र विद्यमानस्य नकारस्य, एवं खलु। ततः गीर्पतिः इति गिरां पतिः इति विग्रहः। तर्हि तत्र धुरांपति इत्यत्र अपि कथयन्नस्ति धूर्पतिः इति, अग्रे धुरांपतिः इति विग्रहः कथयति उभयत्रापि रुवोरुपधाया दीर्घ इकः इति। नाम गिरांपतिः धुरांपतिः, गिर् इति शब्दः भवति खलु वागर्थे, धुर् इत्यपि शब्दः भवति, एवं खलु। धुर् इति शब्दः बहुषु अर्थेषु उपयुज्यते। तत्र रथस्य चक्रं भवति, तस्य चक्रस्य मध्ये विद्यमानः तत्र चक्रद्वयस्य योजनं भवति, येन लौहदण्डविशेषेण अथवा काष्ठदण्डविशेषेण, तस्यापि धूः इति व्यवहारः वर्तते। अन्येपि अर्थाः वर्तन्ते बहु, नाम धुरां पतिः, तत्र उभयत्रापि स्थितिं चिन्तयामः। गिर् पतिः, धुर् पतिः, नाम तदेव लौकिकविग्रहः तु दर्शितः एव अस्ति, अलौकिकविग्रहः अपि अत्र भवति। गिर् आं पतिषु, एवमेव धुर् आं पतिषु,
तदनन्तरं षष्ठीसमासः, तदनन्तरं प्रातिपदिकसंज्ञा, ततश्च लोपः। एवं खलु। तर्हि किम् अवशिष्यते? गिर् पति, धुर् पति इति अवशिष्यते, वा न वा? ततः र्वोरुपधाया दीर्घ इकः इति सूत्रम् अग्रे अस्माभिः पठिष्यते। तेन सूत्रेण प्रकृते नाम उपधायाः दीर्घः भवति। गिर् इत्यत्र उपधावर्णः कः? इकारः। तत्र धुर् इत्यत्र उपधावर्णः कः? उकारः। तत्र तस्य दीर्घः। अतः गीर्पतिः, धूर्पतिः इति लभ्यते। सम्यक्। इदानीं प्रकृते यः रेफः, तस्य रेफस्य पुनः रेफविधानं केन? पत्यादिषु वा रेफः इति। कुतः? यतः करवसाने न तदेव विसर्गस्य प्रकृते नित्यतया प्राप्तिः न स्यात्। विसर्गः यदि स्यात् तर्हि पक्षे तत्र तदेव नाम उपद्मानीयत्वस्यापि प्रसक्तिः स्यात्, वा न वा? अतः विकल्पेन प्रकृते रेफस्य रेफविधानं विसर्गबाधनाय अथवा उपद्मानीयस्य बाधनाय वा क्रियते इति। अहरादिषु अहरादीनां पत्यादिषु वा रेफः। गिर्शब्दः, धुर्शब्दः, एतत् शब्दद्वयम् अहरादिगणे स्वीकृतं वर्तते ग्रन्थकारेण, अतः उदाहरणं प्रस्तुतं वर्तते। पत्यादिषु तु त्रिषु अपि उदाहरणेषु एकः एव शब्दः दृश्यते, पतिः, तावदेव। शब्दान्तरं द्रष्टव्यं, प्रयोगानुसारम् अन्वेष्टव्यं भवतु। अग्रे कथयति उभयत्रापि रोरुपधाया दीर्घ इति दीर्घः इति तु उक्तमेव। ततः अग्रे पश्यन्ति। पक्षे इति मूले उक्तं खलु। पक्षे विसर्गोपध्मानीयो नाम रत्वाभावपक्षे विसर्गस्य कुप्वोः कफौ च इति उपध्मानीयविसर्गौ, एवं खलु। इदुदुपधस्य इति तपरकरणान् न। नाम इदुदुपधस्य च प्रत्ययस्य इत्यत्र इति तत्र तपरकरणं कृतमस्ति। नाम उदुपधस्य अप्रत्ययस्य एव तत्र षत्वं भवति इति खलु अस्माभिः पठितं। परं तत्र तपरकरणम् अस्ति। अत्र तु वयं रोरुपधाया दीर्घ इकः इत्यनेन दीर्घं कुर्मः। अतः गिर् इत्यत्र इदुपधत्वं न भवति, ईदुपधत्वं लभ्यते। धुर् इत्यत्रापि उदुपधत्वं न भवति, ऊदुपधत्वं भवति। इदुपधस्य इत्यस्य तु प्रवृत्तिः तदैव यदि तत्र कश्चन इदुपधः नाम ह्रस्व इकारोपधः ह्रस्व उकारोपधश्च भवति। कुतः? तत्र तपरकरणं वर्तते, इत् उत् इति। समीचीनम्। इदमपि स्पष्टतार्थम् अत्र कथितं व्याख्यात्रा। एतावान् च विशेषः तत्र अहरादीनां पत्यादिषु वा रेफः इति वार्तिकगतः। समीचीनम्। इदानीं वयम् अग्रे गच्छामः, अग्रिमं सूत्रं प्रति प्रविशामः। अग्रिमं च सूत्रं तत्र भवति ढ्रलोपे पूर्वस्य दीर्घोणः इति। तत्र पदपरिचयं प्राप्नुमः। एकं पदं वर्तते, प्रथमं ढ्रलोपे, सप्तमी विभक्तेः एकवचनान्तं भवति। पूर्वस्य षष्ठी विभक्तेः एकवचनं भवति। दीर्घः प्रथमान्तं भवति। अणः इति षष्ठी विभक्तेः एकवचनं भवति। सम्यक्। प्रकृते ढ्रलोपे इत्यस्य विग्रहः यद्यपि
मूले वक्ष्यते। समीचीनम्। आम्, तर्हि मूले यथा विग्रहः उक्तः वर्तते तद्विग्रहम् आदाय एव अग्रे गच्छामः। नाम तदपि स्वीकृत्य एव ढ्रलोपे इत्यस्य विग्रहं वयम् अवगच्छामः। एवं किल? तर्हि तत्र कथयति किं ढरेफौ लोपयति इति तथा। एतादृशः विग्रहः कथम् आगतः तद्विस्तरेण व्याख्यायां स्फुटीभविष्यति। प्रकृते आरम्भात् विग्रहः इत्थं ज्ञेयः। कथं? ढच रेफश्च ढ्रौ इतरेतरयोगद्वन्द्वः भवति। समीचीनं। ढ्रौ लोपयति इति ढ्रलोपः। एवं खलु? तस्मिन् ढ्रलोपे इति। सम्यक्। अन्येषु पदेषु सूत्रे तत्र समासः नास्ति। सम्यक्। तर्हि भवन्तः पश्यन्तः सन्ति षष्ठाध्यायस्य तृतीयपादस्य 11अधिकशततमम् इदं भवति तत्र सूत्रम्। समीचीनम्। आम्, भवतु नाम। ततः इदानीं व्याख्याम् अनुसरामः। किं कथयति व्याख्याता तत् पश्यामः। कथयति रः इति षष्ठी। ढोढे रः इति षष्ठी ढोढे लोपः इत्यतः लोपः इत्यनुवर्तते। ओ नैव, क्षन्तव्यः, दोषः आचरितः मया। पूर्वं तु रोरि इति सूत्रमस्ति खलु। अतः किमिदं कुतः रः इति षष्ठी इति कथयति। भवतु नाम। तर्हि रोरि इति आदौ व्याख्यामः, ततः परं ढ्रलोपे इत्यत्र आगच्छामः। भवतु नाम। रोरि। समीचीनं। तत्र रः इति षष्ठ्यन्तम् इत्यस्य विषये कथयति व्याख्याता। रः इति षष्ठ्यन्तं तत्र च रि इति सप्तम्यन्तं तदस्माभिः ज्ञेयं। ऋ इति व्यञ्जनभूतस्य शब्दस्य रः इति षष्ठ्यन्तं, ऋ इत्यस्य सप्तमी विभक्तेः एकवचने रि इति सप्तम्यन्तं। तत्र कथयति ढोढे लोपः इत्यतः लोपः इत्यनुवर्तते। नाम तस्मात् लोपः इत्यस्य अनुवर्तनं भवति। तदाह रेफस्य रेफे परे लोपः भवति। नाम यदा रेफः परतः भवति ततः पूर्वं यदि रेफः भवति तर्हि तस्य रेफस्य लोपो भवति इत्यर्थः। सम्यक्। अतः तत्र पुनर्रमते इति स्थिते प्रथमरेफस्य लोपः इति। नाम उदाहरणं स्वीकृत्य खलु गन्तव्यम्। अतः पुनर्रमते। तर्हि पश्यन्तु, पुनरिति अव्ययं रेफान्तं। तत्र विद्यमानः यः रेफः तस्मात् परतः अपि अस्ति रेफः रमते इति क्रियापदस्य आद्यः यः श्रूयमाणः वर्तते सः। अतः पुनर् इत्यत्र रेफस्य लोपः। का स्थितिः लभ्यते? पुनरमते इत्यवस्थायाम् आरभ्यते अग्रिमं सूत्रं। किं? ढ्रलोपे पूर्वस्य दीर्घोणः। इदानीं कुर्मः अत्र विचारम्। पदच्छेदादिकं पूर्वमुक्तमेव आसीत्। ढ्रलोपे इति सप्तम्यन्तं, पूर्वस्य इति षष्ठ्यन्तं, दीर्घः इति प्रथमान्तम्, अणः इति षष्ठ्यन्तम्। समीचीनम्। अणः इत्यस्य विशेषणं भवति किं? पूर्वस्य इति। सम्यक्। ततः विग्रहः क्रियते ढ्रलोपे इत्यस्य पदस्य। पश्यन्तु, ढच रेफश्च ढ्रौ। कः समासः इति चेत्
इतरेतरयोगद्वन्द्वः इति उक्तं किल। ततः तौ लोपयति इति ढ्रलोपः। नाम ढ्रलोपः कः? अत्र ढ्रलोपः इत्यस्य विशिष्टः अर्थः नाम ढकारं रेफं च लोपयति। नाम ढकारस्य रेफस्य च लोपं कारयति। यः सः ढ्रलोपः भवति इत्यर्थः। यथा उदाहरणे उपरि नाम यदुदाहरणम् अस्माभिः आरब्धं वर्तते पुनर्रमते इति, तत्र नाम तत्र या स्थितिः लब्धा वर्तते तत्र कः ढ्रलोपः इति तत्रैव अवगच्छन्तु आदौ एतां व्युत्पत्तिं पुरस्कृत्य। एषा च व्युत्पत्तिः कथं सिद्धा भवति तदपि वयम् अग्रे द्रक्ष्यामः। एवं किल। आं तर्हि तत्र ढच रेफश्च ढ्रौ एवं किल। तौ लोपयति इति ढ्रलोपः वा न वा इत्युक्तं। तर्हि प्रकृते पुनर्रमते इत्यत्र पश्यन्तु। वस्तुतः लोपः केन सूत्रेण? रोरि इत्यनेन। परन्तु लोपः कारितः येन, नाम लोपं कर्तुं निमित्तभूतः यः वर्णः सः कः? रेफः एव खलु। नाम पुनर्रमते इत्यत्र पुनर् इत्यस्य रेफस्य लोपं कारितवान् कः? रमते इत्यत्र विद्यमानः रेफः। अतः तत्र विद्यमानः यः रेफः सः रेफं लोपयति, अर्थात् तस्य लोपं कारयति। केन सूत्रेण? रोरि इत्यनेन सूत्रेण। यदि रेफः परतः न स्यात् तर्हि पुनर् इत्यस्य रेफस्य लोपः भवितुमर्हति वा? न खलु। अतः अस्य रेफस्य लोपं कारयति एषः परतः विद्यमानः रेफः। अतः एषः रलोपः। यत्र ढकारः पूर्वं वर्तते ततः परतः ढकारः वर्तते, तत्र प्रथमढकारस्य लोपं कारयितुं यदि परतः विद्यमानः ढकारः निमित्तभूतः तर्हि सः ढकारः ढलोपः। अतः उभयोः अपि समासेन अत्र उक्तं ढ्रलोपः इति। ढकारस्य च लोपस्य उदाहरणम् अग्रे द्रक्ष्यते। एवं किल। तर्हि तत्र नाम ढकारे परतः पूर्वं विद्यमानस्य ढकारस्य, रेफे परतः पूर्वं विद्यमानस्य च रेफस्य लोपं कारयितुं निमित्तभूतः यः रेफः अथवा ढकारः भवति सः ढ्रलोपः इत्युच्यते। यदि रेफः एव तर्हि रलोपः इत्यपि वक्तुं शक्नुमः। सः रेफः रेफस्य लोपं कारयितुं निमित्तीभूतः, अतः एषः रेफः रलोपः। एवमेव अयं ढकारः पूर्वं विद्यमानस्य ढकारस्य लोपं कारयितुं निमित्तभूतः, अतः अयं ढकारः ढलोपः। तत्र लाघवेन एकेन एव पदेन उभयोः तत्र उभयोः विषये सूत्रे उक्तं ढ्रलोपे इति। युगपत् एकस्मिन्नेव उदाहरणे तु ढ्रे परतः ढ्रस्य लोपः स्यात् इति तु न सम्भवति वा न वा। ढकाररेफयोः परतः ढकाररेफयोः लोपः स्यात् इति तु न सम्भवति। अतः क्रमशः अत्र रेफे परतः रेफलोपस्य एकम् उदाहरणं स्वीकर्तव्यं स्यात्, ढकारे परतः ढकारस्य लोपस्य एकम् उदाहरणं स्वीकर्तव्यं स्यात्, स्वीकरिष्यते च, स्वीक्रियमाणं च वर्तते एव वा न वा। तर्हि ढ्रलोपे इत्यनेन
रेफलोपप्रसङ्गे रेफः ढ्रलोपः अवगन्तव्यः अथवा रलोपः अवगन्तव्यः। ढलोपप्रसङ्गे ढकारः ढ्रलोपः अवगन्तव्यः अथवा ढलोपः अवगन्तव्यः इति विशेषः। समीचीनं। पश्यन्तु तर्हि किं कथयति, ढच रेफश्च ढ्रौ तयो लोपयति इति ढ्रलोपः। समीचीनं। ततः ण्यन्तात् कर्मण्युपपदे अण् उपपदसमासः इति। एवं खलु। नाम प्रकृते लुप् इति धातुः, तस्मात् अण्यन्तात् नाम णिजन्तात्, अणिजन्तः सः धातुः, णिच प्रत्ययान्तात् धातोः कर्मण्युपपदे अण् कर्मण्यण् इत्यनेन, अर्थात् ढ्रौ ढ्रौ कर्म वर्तते अत्र। यथा कुम्भं करोति इति कुम्भकारः इति भवति खलु, तद्वदेव अत्रापि ढ्रौ लोपयति इति ढ्रलोपः। परन्तु कुम्भं करोति इत्यत्र णिजन्तः प्रयोगः नास्ति। प्रकृते तु णिजन्तः प्रयोगः नाम ण्यन्तं धातुम् आदाय, ण्यन्तं क्रियापदमादाय नाम णिजन्तात् धातोः अत्र विग्रहः प्रदर्श्यते। कथं? तदेव ढ्रौ लोपयति इति ढ्रलोपः इति। तर्हि कर्म किं? ढ्रौ। ण्यन्तः धातुः कः? लोपि। एवं खलु। तस्य णिजन्तत्वात् सनाद्यन्ताधातवः इत्यनेन धातु संज्ञा भवति। ततः अण् केन? कर्मण्यण्। ताञ्च व्यवस्थां वयम् उपपदसमासे समासेषु श्रोष्यामः। एवं किल। अग्रे कथयति, तदेव उपपदसमासः उपपदमतिङ् इत्यनेन, तदपि अग्रे ज्ञास्यते। सम्यक् कथयति, ढलोपनिमित्तं रेफलोपनिमित्तं च विवक्षितं। तदेव ढलोपनिमित्तं कः? ढकारः। ढलोपस्य कृते निमित्तम् अर्थात् कारणं ढकारः, सः ढ्रलोपपदेन विवक्षितः। अपि च रेफस्य उदाहरणे रेफलोपनिमित्तं कः इति चेत् रेफः, सः प्रकृते ढ्रलोपशब्द, सोऽपि प्रकृते ढ्रलोपशब्देन विवक्षितः इत्यर्थः। कथयति, तच्च ढकाररेफात्मकमेव इति। न वा? ढकारे नाम ढकारे परे ढकारस्य लोपः भवति, रेफे परे च रेफस्य लोपः भवति इति वयं जानीमः खलु। अतः तत्र ढ्रलोपः कः? ढकारः अपि च रेफः एव, यः परतः विद्यमानः वर्तते स एव ढ्रलोपः इति कथयति। ढोढे लोपः, रोरि इति तयोरेव ढ्रलोपनिमित्तकत्वात् इति। ढोढे लोपः इत्यनेन यदि ढकारस्य लोपः कर्तव्यः, पूर्वढकारस्य लोपः कर्तव्यः, तर्हि ढकारः एव निमित्ततया परतः अपेक्षितः। रोरि इत्यनेन यदि पूर्वरेफस्य लोपः कर्तव्यः, तर्हि रेफः एव परनिमित्ततया तत्र आश्रीयते। एवं खलु। इति तयोरेव, तयोः नाम ढरेफयोः एव ढ्रलोपनिमित्तत्वात्, नाम तयोः एव तत्र ढकारस्य रेफस्य च लोपं कर्तुं निमित्तत्वं भवति इति कथयति। सरलीकृत्य पुनः अग्रे कथयति, तथा च ढलोपनिमित्ते ढकारे रेफलोपनिमित्ते रेफे च परतः पूर्वस्य अणः दीर्घः इति फलति। पूर्वं विद्यमानः यः अण् तस्य दीर्घो भवति इति तत्र फलति इत्यर्थः। अयम् अर्थः लभ्यते। समीचीनं। तदाह ढरेफौ इत्यादिना मूले पश्यन्तु, स्पष्टता भविष्यति। नाम मूले अपि तत्र स्पष्टतार्थं ढरेफौ लोपयति इति तथा, नाम एवं रीत्या अत्र विग्रहो भवति इति विग्रहं कृत्वा तदनन्तरम् उक्तवान्, तस्मिन् वर्णे अर्थात् ढकारे रेफात्मके परे
पूर्वस्य अणः दीर्घः स्यात् इति। नाम तस्मिन् वर्णे कस्मिन् वर्णे ढ्रलोपाख्ये वर्णे ढ्रलोपः कः ढकारः रेफः च तदेव अर्थात् इतोपि स्पष्टीकुर्वन् मूले कथ्यते अर्थात् ढकारे रेफात्मके परे नाम ढकारे वर्णे अपि च रेफात्मके वर्णे अर्थात् ढकारे वा अथवा रेफे वा परतः पूर्वस्याणः दीर्घः स्यात् नाम लोपः जातः भवति लोपानन्तरं सः ढ्रलोपः अपि परतः स्थितः स्यात् ढ्रलोपः नाम ढकारः अपि च रेफः तादृशे ढ्रलोपे परतः पूर्वः यः अण् नाम तस्मात् ढ्रलोपात् पूर्वं यः अण् तस्य अणः दीर्घो भवति समीचीनं व्याख्याता अत्र किमपि कथयति ढलोपे रेफ पूर्वे च पूर्वस्याणः दीर्घः इति तु न व्याख्यातम् आम् अपि च अस्तु अत्र किञ्चित् अतिरिक्तः विचारः मध्ये अस्ति उदाहरणानि साधनीयानि सन्ति सामान्येन तद् उदाहरणं यदारब्धं वर्तते अस्माभिः तद्विषये उक्त्वा अग्रे गच्छामः तत्र पुनर्रमते रोरि इत्यनेन लोपः खलु कृतः पुनरमते ततः परं तत्र दीर्घः ढ्रलोपे पूर्वस्य दीर्घोणः ढ्रलोपः कः वर्तते परतः रेफः ततः पूर्वं विद्यमानः अणकः इति चेत् नकारोत्तरवर्ती अकारः तस्य दीर्घः अतः पुनारमते इति भवति समीचीनम् अस्तु इमानि उदाहरणानि अग्रे वक्ष्यन्ते परन्तु सद्यः सूत्रार्थं परिचाय्य किञ्चित् तत्र सैद्धान्तिकः विचारः यः अवगतः वर्तते तत् सैद्धान्तिकविचारं शृण्वन्तः उदाहरणस्थविचारात् कदाचित् वयम् अन्यत्र न गच्छेम इति कृत्वा एकम् उदाहरणम् आदावेव मया भवतां पुरतः उपस्थापितम् तद् यद्यपि व्याख्यात्र वक्ष्यते पुनः द्रक्ष्यामः चिन्ता मास्तु इदानीम् अत्र आगच्छन्तु किं कथयति ढलोपे रेफलोपे च पूर्वस्याणः दीर्घः इति तु न व्याख्यातम् नाम या व्याख्या एतावता ढ्रलोपे पूर्वस्य दीर्घोणः इत्यस्य सूत्रस्य अस्माभिः कृता अथवा तस्य सूत्रार्थः यः एतावता अस्माभिः दृष्टः तथैव युक्तः सः यदि एवं तत्र व्याख्या क्रियेत कथं ढलोपे रेफलोपे च पूर्वस्य अणः दीर्घः इति यदि व्याख्यानं क्रियेत तर्हि का आपत्तिः तदेव कथयन्नस्ति ढलोपे रेफलोपे च पूर्वस्य अणः दीर्घः इति तु न व्याख्यातं यदि एवं रीत्या व्याख्या क्रियते स्म तदा अग्रे पश्यन्तु तथा सति चयनीयम् इति अनीयरप्रत्ययान्ते तस्य लोपः इति रेफलोपे यकारात् अकारस्य अग्रिमा या पङ्क्तिः अस्ति तस्याः अन्ते पश्यन्तु दीर्घापत्तेः इत्यत्र अन्वयः वर्तते चकार चचार इत्यतः आरभ्य या पङ्क्तिः आरब्धा तां पङ्क्तिं तु पश्चात् कथयिष्यामि परन्तु पूर्वं तत्र एतावतीं पङ्क्तिमेव पश्यन्तु नाम तथा सति इत्यतः आरभ्य यकारादकारस्य दीर्घापत्तेः नाम यकारादकारस्य इति अर्धविरामात् पूर्वं या पङ्क्तिः अस्ति तत्र दीर्घापत्तेः इति योजयित्वा पङ्क्तिम् अवगच्छामः एतावतीमेव पङ्क्तेः अर्धभागं पश्चात् कथयिष्यामि आदौ एतावत्याः एव समन्वयनं भवतु तर्हि
ढलोपे रेफलोपे च पूर्वस्य अणः दीर्घः इति यदि व्याख्यायेत तर्हि आपत्तिः का इति आपत्तिं प्रदर्शयति। तत्र पश्यति, चयनि आपत्तिः नाम प्राप्तिः अथवा अनिष्टापत्तिः प्रकृते अवगन्तव्या। चयनीयम् इति अनीयरप्रत्ययान्ते चयनीयम् इति इत्यत्र चयने इति धातोः तव्यतव्यानीयरः इत्यनेन अनीयरप्रत्ययः खलु क्रियते। का स्थितिः? ची अनीय अनीयर इत्यत्र यः वर्तते रेफः तस्य रेफस्य लोपः खलु क्रियते। अनीय इति खलु अवशिष्यते अनीयर इत्यस्य प्रत्ययस्य। तर्हि तत्र चि अनीय इत्यवस्थायां चि इत्यत्र यः इकारः तस्य गुणः भवति चे अनीय। एकारस्य अयादेशः एचोयवायावः चय अनीय चयनीय सु अं पूर्वरूपादिकं विधाय चयनीयम् इति रूपं प्राप्नुमः। समीचीनं। तत्र अवधानं कुर्वन्तु। अनीयर् अत्र रेफस्य लोपः कृतः खलु। केन? तस्य लोपः कथं? यतः सः इतिसंज्ञकः इतिसंज्ञकेन हलन्त्यम् इत्यनेन, अतः तस्य लोपः खलु क्रियते। अतः चयनीय इत्यवस्थायां यदि तत्र ढलोपे रेफलोपे च पूर्वस्य अणः दीर्घः भवति इति यदि विग्रहः उच्येत, अथवा एवं रीत्या यदि ढलोपे पूर्वस्य दीर्घोणः इत्यनेन इत्यस्य सूत्रस्य व्याख्या क्रियेत, तर्हि कः अर्थः? नाम रेफलोपे परतः, नाम रेफस्य लोपः यदा परतः भवति तदा पूर्वस्य अणः दीर्घः स्यात् इति अर्थः खलु स्यात्। तर्हि पश्यन्तु, चयनीयर् इत्यत्र रेफस्य लोपं खलु कुर्मः। केन? तस्य लोपः। तादृशरेफस्य लोपे परतः, एवं खलु, तत्र लोपः अस्ति। लोपः यद्यपि अदर्शनं, तादृश अदर्शने परतः अथवा तादृशे लोपे परतः, तथापि लोपः तत्र अस्ति। यद्यपि न दृश्यते सः, परन्तु लोपकार्यं तु अस्ति एव खलु। तादृशे लोपे परतः पूर्वस्य अणः दीर्घः भवति, तर्हि ततः पूर्वम् अणकः इति चेत् चकारोत्तरवर्ती अकारः, नैव यकारोत्तरवर्ती अकारः, एवं किल। तस्य अणः दीर्घः स्यात्। तर्हि चयनीया, ततः सु अं पूर्वरूपादिकं कृत्वा चयनीयाम् इति रूपं स्यात्। नपुंसकलिङ्गे अपि तत्तु अनिष्टं। चयनीया इति प्रातिपदिकं तु नापेक्षितमेव, चयनीय इत्येव प्रातिपदिकं। ततः एव त्रिषु लिङ्गेषु चयनीयः, चयनीयं, चयनीया इत्यादीनि रूपाणि भवन्ति। तदेव दीर्घः, तदेव इदानीं पुनः पश्यन्तु। नाम तथा सति चयनीयम् इत्यत्र, तथा सति नाम ढलोपे रेफलोपे च पूर्वस्य अणः दीर्घः स्यात् इत्येवं यदि सूत्रार्थः क्रियेत, तर्हि चयनीयम् इत्यत्र चयनीयम् इति अनीयरप्रत्ययान्ते इति अर्थात् इत्यत्र इति प्रयोगे इत्यर्थः। तस्य लोपः इति रेफलोपे यकारात् अकारस्य, नाम चयनीय इत्यत्र यकारात् परतः यः अकारः तस्य दीर्घापत्तेः, नाम दीर्घः प्राप्तः स्यात्, सः नापेक्षितः। अतः एवं रीत्या व्याख्यानं कर्तव्या। तत्र ढलोपे परतः पूर्वस्य अणः दीर्घः स्यात् इत्येव तत्र व्याख्या कर्तव्यः। न तु तत्र ढलोपे रेफलोपे च परतः। तत्र ढलोपः यथा विग्रहः उक्तः, तद्विग्रहानुसारं तादृशढकारे तादृशे रेफे च परतः इति अर्थः तत्र ग्राह्यः। एवं खलु।
ततः अग्रे तत्र पङ्क्तेः अर्धं भागं पश्यन्तु। चकार चचार नाम अन्याम् अनिष्टापत्तिं कथयति। अधुना किं कथयति? चकार चचार इत्यादौ अभ्यासे अकारस्य च हलादिशेषेण रेफलोपे दीर्घापत्तेः इति। एकम् अवगच्छन्तु। चकार इत्यत्र चचार इत्यत्रापि तद्वदेव भवति। तत्र चकार इत्यत्र कृ इति धातुः भवति। एवं खलु? तत्र कृ धातोः तद् लिट् प्रत्ययः भवति। लिट् लकारोपि प्रत्ययस्तु अस्ति एव। तस्य लिटः णलादेशः एवं किल? तत्र णलि सति धातुः यः भवति तस्य धातुः कः? कृ इति धातुः। तस्य वृद्धिः भवति कार इति। एवं खलु? कृ इति आसीत् खलु? कार कार अ णलः अ अवशिष्यते। धातोः द्वित्वं लिट् धातोरनभ्यासस्य कारकार अ समीचीनं। ततः तत्र अग्रे न एवं न, अत्र वृद्धिः पश्चात् भविष्यति। अत्र आदौ कः क्रमः इति चेत् कृ इति धातुः खलु णल् इति प्रत्ययः कृतः। तर्हि णलि परतः आदौ लिटि धातोरनभ्यासस्य इत्यनेन सूत्रेण धातोः द्वित्वं कर्तव्यं खलु? का स्थितिः? कृ कृ णल् णलः अवशिष्यते जानीमः। ततः तत्र एकं सूत्रम् उरुत् इति। उरुत् इत्यनेन सूत्रेण अभ्यासः अस्ति खलु? अभ्यासः नाम द्वित्वं ययोः कृतः। तत्र प्रथमतया विद्यमानः यः वर्तते कृ इति, तस्य अदादेशः अत् इति आदेशः सचरपरः सन् प्रवर्तते इति। सम्यक्। का स्थितिः जायते? कर् कृ अ। सम्यक्। ततः कुहोश्चुः इत्यनेन ककारस्य चकारः चर् कृ अ। सम्यक्। तत्र इदानीम् आगत्य हलादिशेषः इति सूत्रं भवति। तेन किमुच्यते? अभ्यासस्य आदिहल् शिष्यते अन्यहलो लुप्यन्ते इति उच्यते तेन। एवं खलु? तर्हि अत्रैव अस्माकं विचारः यः अत्र प्रवर्तमानः वर्तते तस्य विचारस्य प्रकृते एव सम्बन्धः वर्तते चकार इत्यस्य अस्मिन् घट्टे। तर्हि का स्थितिः? चर् कृ अ। चर् कृ अ इत्यवस्थायां हलादिशेषः इत्यनेन चर् इत्यत्र विद्यमानः यः रेफः तस्य लोपः क्रियते। किमवशिष्यते? च कृ अ। समीचीनम्। इदानीं यदि रेफलोपे परतः इति व्याख्यानं यदि क्रियेत तर्हि प्रकृते रेफलोपे सति अथवा रेफलोपे परतः तस्मात् पूर्वं यः चकारोत्तरवर्ती अकारः तस्य दीर्घः स्यात्। दीर्घः यदि स्यात् तर्हि किं स्यात्? चाकृ अ। तदनन्तरम् अचोङ्यणिति इत्यनेन वृद्धिः नाम कृ इत्यत्र आर् वृद्धिः नाम द्वितीयः यः कृ इति अस्ति तस्य स्थाने आर् इत्येवं रीत्या वृद्धिवर्णः स्यात्। एवं खलु? तर्हि चाकार इति रूपं स्यात्। वस्तुतः चाकार इति तु नापेक्षितं, चकार इत्येव रूपम् अपेक्षितम्। अतः एव ढरेफौ लोपयति यः सः ढ्रलोपः तादृशे ढ्रलोपे वर्णे परतः स च ढकारः रेफः एव। न तु ढलोपे परतः अथवा न तु ढकारस्य लोपे परतः अथवा रेफस्य लोपे परतः इति व्याख्यानं कर्तव्यम्।
तथा चेत् चाकार इत्यत्र चर कृ इत्यत्र रेफस्य लोपे परतः चकारोत्तरवर्तिनः अकारस्य दीर्घः स्यात्। चाकारः इति अनिष्टः प्रयोगः स्यात्। अपेक्षितस्तु चकार एव। तदर्थम् अतीव विचिन्त्य अत्र विग्रहः आश्रितः वर्तते। तस्य नाम एवं रीत्या व्याख्यानं कृत्वा ढ्रलोपे वर्णे परतः इति व्याख्यानं कृतं वर्तते, न तु ढ्रलोपे परतः इति व्याख्यानं। यतः ढ्रलोपः इत्यस्य उभयथापि तत्र ढ्रलोपे इत्यस्य उभयथापि अर्थः सम्भवति। ढ्रलोपः कश्चन वर्णोऽपि, कुतः ढ्रलोपौ लोपयति, ढ्रौ लोपयति, अतः ढकारस्य लोपः ढलोपः, रेफस्य लोपः रलोपः, ढ्रलोपः, तस्मिन् ढ्रलोपे अयमपि अर्थः भवितुमर्हति, परन्तु एतादृशः अर्थः नापेक्षितः। सम्यक्। इदमेकम्। अपरञ्च चचार इत्युक्तं, तत्रापि एवमेव समानः एव विचारः, धातुः भिन्नः तावदेव। चरधातुः लिट् प्रत्ययः, लिटः णलादेशः, धातुः द्वित्वं, चरचर अ। तत्र हलादिशेषः इत्यनेन रेफस्य लोपः, अभ्यासस्य रेफस्य लोपः। तर्हि तस्मिन् लोपे परतः, नाम रेफलोपे परतः अकारस्य, चकारोत्तरवर्तिनः अकारस्य लुक् खलु स्यात्। तर्हि चचार इति न स्यात्, नैव लुक् न, दीर्घः खलु स्यात्। केन? ढ्रलोपे पूर्वस्य दीर्घोणः यदि प्रकारान्तरेण व्याख्यानं क्रियते तर्हि चचार इति रूपं न स्यात्, चाचार इति रूपं स्यात्। चाचार इति तु नापेक्षितं, चचार इत्येव अपेक्षितम्। इदानीं पश्यन्तु, पङ्क्तिः मन्ये भवतां पूर्णतया अवगता स्यात्। चकार चचार इत्यादौ अभ्यासे अकारस्य च हलादिशेषेण रेफलोपे दीर्घापत्तेः, नाम एषा दीर्घापत्तिः स्यात्। एषा आपत्तिः अनिष्टापत्तिरेव, इष्टापत्तिः न। आपत्तिः नाम प्राप्तिः, वा न वा? अतः एषु प्रयोगेषु अनिष्टत्वं न प्रसरेत्। तदर्थं प्रकृते ढ्रौ लोपयति यः सः ढ्रलोपः भवति इति विशिष्टं विग्रहं, शास्त्रसम्मतमेव विग्रहम् आश्रित्य अत्र समन्वयनं कृतं वर्तते। समीचीनम्। इदानीम् उदाहरणानि प्रस्तौति। पुनरमते, पुनररमत इति स्थिते, एषा स्थितिः पूर्वमपि स्वीकृता आसीत्। रोरीति रेफलोपः, तन्निमित्ते रेफे परे, नाम रेफलोपार्थं निमित्तभूतः यः रेफः, तस्मिन् रेफे परे नकारात् अकारस्य दीर्घः। अतः पुनरमते, नाम नकारात् परतः विद्यमानः यः अकारः तस्य दीर्घः। पुनरमते इति उदाहरणं भवति। आम्, संहिता यदि न विवक्षिता तर्हि तु सन्धिकार्यं न भवति, तदा तु पुनः रमते इत्यपि प्रयोक्तुं शक्यते, नास्ति क्लेशः, वा न वा? द्वितीयम् उदाहरणं प्रस्तौति। हरिरम्य इति, तत्र स्थितिं दर्शयति व्याख्याता। हरिसरम्य इति स्थिते ऋत्वे, नाम तत्र हरिशब्दात् सुप्रत्ययः, केन? स्वौजस्मौट् इत्यादिना, एवं खलु। अतः तत्र सु इत्यस्य किम् अवशिष्यते? स अवशिष्यते। हरिसरम्य इति स्थिते ऋत्वे, ऋत्वं केन? ससजुषोरुः इत्यनेन। हरिरुरम्य, तस्य किम् अवशिष्यते? रेफः, उकारस्य इतसंज्ञा भवति खलु तत्र, एवं खलु। तर्हि का स्थितिः? हरिरम्य, ततः रोरि इत्यनेन रेफलोपः, हरिरम्य।
सम्यक्। अनेन दीर्घः नाम ढ्रलोपः अत्र कः? रेफः, रम्य इत्यस्य रेफः यः कुतः सः हरिर् इत्यत्र रेफस्य लोपाय निमित्तभूतः सम्पन्नः अतः। सम्यक्। ततः रेफोत्तरवर्ति नाम हरि इत्यत्र रेफोत्तरवर्ति यः इकारः तस्य दीर्घः हरीरम्यः इति प्रयोगः भवति। रम्यः अर्थात् रमणीयः इति। तृतीयं शम्भूराजते कथयति शम्भुसराजते इति स्थिते। एवं खलु शम्भुशब्दात् सुप्रत्ययः तत्र विद्यमानस्य सकारस्य ऋत्वं सजुषोरुः इत्यनेन तस्य रेफः अवशिष्यते। शम्भुर्राजते इति। एवं खलु। ततः ढ्रलोपे पूर्वस्य दीर्घोणः इत्यनेन लोप तत्र शम्भु इत्यत्र भकारोत्तरवर्तिनः उकारस्य दीर्घः शम्भूराजते तदेव च उक्तवान्। शम्भूराजते इति स्थिते ऋत्वे, शम्भुसराजते इति स्थिते ऋत्वे अर्थात् स सजुषोरुः इत्यनेन ऋत्वं रेफलोपे केन रोरि इत्यनेन अनेन दीर्घः अनेन नाम केन ढ्रलोपे पूर्वस्य दीर्घोणः इत्यनेन दीर्घो भवति इति। कथयति त्रयाणाम् उदाहरणात् पूर्वेण एव णकारेण अत्र अण गृह्यते इति सूचितम्। पश्यन्तु, प्रथमम् उदाहरणं दृष्टं खलु। पुनारमते तत्र कस्य दीर्घः कृतः? अकारस्य। अकारः अणप्रत्याहारे प्रथमः वर्णः। द्वितीयम् उदाहरणं हरीरम्यः तत्र कस्य दीर्घः कृतः? इकारस्य। इकारः अणप्रत्याहारस्थः द्वितीयः वर्णः। ततः शम्भूराजते इत्यत्र कस्य दीर्घः कृतः? उकारस्य। उकारः अणप्रत्याहारस्थः तृतीयः वर्णः। एवं खलु। अतः शम्भूराजते इति तत्र नाम अकारस्य इकारस्य उकारस्य च क्रमशः वर्णत्रयस्य उदाहरणं दृष्टम्। एतद्वर्णत्रयमेव च अणप्रत्याहारे अन्तर्भवति वा न वा? अ इ उण् अ इ उ। एवं खलु। तर्हि व्याख्याता किं कथयन्नस्ति तत् पश्यन्तु। त्रयाणाम् उदाहरणात् नाम अत्र त्रीणि उदाहरणानि यानि दत्तानि एतेषां त्रयाणाम् अत्र उदाहरणत्वात् अथवा उदाहरणदानात् पूर्वेण एव णकारेण अत्र अण गृह्यते। नाम अत्र अण यः अस्ति सः पूर्वेण एव णकारेण गृह्यते इति सूचितम्। एषा सूचना प्रदत्ता ग्रन्थकारेण। परेण णकारेण अत्र अण नैव गृह्यते इति। एवं खलु। परेण णकारेण अण क्व गृह्यते इति वयं जानीमः खलु। तत्र ढ्रलोपे क्षन्तव्यः अणुदित्सवर्णस्य चाप्रत्ययः इति सूत्रपठनवेलायां तत्र अस्माभिः दृष्टं यत् तत्र सिद्धान्तः कृतः यत् तत्रैव परेण णकारेण इतरत्र सर्वत्रापि अष्टाध्याय्यां पूर्वेण एव णकारेण अण गृह्यते। प्रकृतेपि पूर्वेण एव णकारेण गृह्यते। तर्हि तत्र कुतः एवम् उच्यते, कथञ्च एवम् उच्यते इति चेत् व्याख्यानात्। तद्व्याख्यानसमयः अधुना अत्र उपस्थितः वर्तते। नाम परेण णकारेण अन्यत्र सर्वत्रापि यदि अणप्रत्याहारः गृह्येत तर्हि का अनिष्टता स्यात्। सा अनिष्टता इदानीम् अग्रे अत्र अस्माभिः पठिष्यते। दृढः वृढः तद् अग्रिमे पाठे ज्ञास्यते। अद्यतनपाठे तावत् अयमेव विशेषः, एतावानेव विशेषः। अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च स्वादिसन्धिप्रकरणस्य
अस्य अस्माकं क्रमे 9मः एषः पाठः सम्पन्नतां गतः।